सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। कूष्माण्डा शुभदास्तु मे। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। कूष्माण्डा शुभदास्तु मे। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। कूष्माण्डा शुभदास्तु मे। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। कूष्माण्डा शुभदास्तु मे। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। कूष्माण्डा शुभदास्तु मे। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। कूष्माण्डा शुभदास्तु मे। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। कूष्माण्डा शुभदास्तु मे।